नमस्ते प्रिय प्रेक्षकाः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। APP अथवा आम आदमी दले राष्ट्रीय प्रकम्पनं कृत्वा वरिष्ठनेता राज्यसभा सामाजिकश्च राघव छद्दा महोदयः भाजपा दले प्रविष्टवान् अस्ति। अशोक मित्तल संजीव पाठक महोदयाभ्यां साकमेव अस्य भाजपा दल प्रवेशनम। राज्यसभायाम् आम आदमी दलस्य त्रिषु द्वयोः अङ्गयोः परिपूर्ण समर्थनम् अस्तीति राघव छन्द महोदयः प्रस्तावितवान्। शासनघटनापराः व्यवस्थाः परिपाल्य एव भाजपा दले प्रविशति इति च सः प्रास्तौत्। अस्मिन् वर्षे एकमासस्य प्रथमवारे आम आदमी दल नेतृत्वं राज्यसभायाः उपनेतृत्वस्थानात् श्री राघव छन्द महोदयं निष्कासितवान् आसीत्। ततः प्रभृति सः आम आदमी दलात् दूरं धारयन् नरेन्द्रमोदी महोदयस्य प्रधान विमर्शकस्थानात् मन्दं प्रतिनिवृत्तश्च अभवत्। कर्णाटकराज्ये वैद्युतवाहनेभ्यः सर्वकारेण कृता रथ्याकरसौजन्यं स्थगयितुं सर्वकारः निश्चिकाय। चतुश्चक्रवैद्युतवाहनानां सौजन्यमेव सर्वकारेण स्थगितमस्ति। 25 लक्षं यावत् मूल्ययुक्तं कार् जीप् प्रभृति वाहनानां कृते 10% करः सौजन्यरूपेण कृतमस्ति। सौजन्यस्थगितपश्चात्तले 10 लक्षरूप्यकाणाम् अधः मूल्यवतां वाहनानां 5% 10 लक्षोपरि मूल्यवतां वाहनानां कृते 8% 25 लक्षोपरि वर्तमानां वाहनानां कृते 10% करमपि दातव्यमस्ति। एतद्वारा करविषये 50-200 कोटिरूप्यकाणि राजस्वमेव कर्णाटकसर्वकारः लक्ष्यीकरोति। धन्यवादः।